मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजौ भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषा भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारको महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तो जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिश्लोकैर्यस्तौति च धरासुतं महतिं श्रियमाप्नोति यपरो धनदो युवाः ॐ स्वः भुवः भुः ॐ सः क्रों क्रीं क्रां ॐ